तस्माच्छास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गी प्रचोदयात्। महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। वाग्देवी च विद्महे ब्रह्मपत्नी च धीमहि तन्नो वाणी प्रचोदयात्। Welcome to all devotees. Since Navaratri is to be celebrated from tomorrow, I am giving you an instruction to do every day puja for Navaratri. Each and every day we have to perform puja. One day it will take only 7 minutes to perform a speedy puja for this speedy world. Hence, hear it and chant it every day. Spend 7 minutes for getting all the aishwaryams, all the good things to you. Wish you all the best. Today, the first day puja. Om Ratne kalpitamasanam himajalaihi स्नानं च दिव्याम्भरं नानारत्नविभूषितं ऋतुमदामोदाङ्कितं चन्दनं जादीचम्भगबिल्वपत्ररचितं पुष्पं च धूपं तदा दीपं देवि दयामयी भगवती हृत्कल्पदं गृह्यताम्। After chanting this sloka, you just offer some flowers to the goddess. Om Pavanayai Namaha Padau Pujayami. Om Gunavatyai Namaha Gulfau Pujayami. Om Jagadvandyayai Namaha Jange Pujayami. Om Jalajasanayai Namaha Januni Pujayami. Om Uttamayai Namaha Uru Pujayami. Om Kamalasanapriyayai Namaha Kadim Pujayami. Om Nana Vidyayai Namaha Nabhim Pujayami. Om Vanyai Namaha Vakshastalam Pujayami. Om Kalatmigayai Namaha Kujau Pujayami. Om Kambugandhai Namaha Kandam Pujayami. Om Bhasharubinnai Namaha Bahun Pujayami. Om Chirantanayai Namaha Chibugam Pujayami. Om Mugdasmidayai Namaha Mugham Pujayami. Om Lokamatre Namaha Netre Pujayami. Om Lalitagritte Namaha Laladham Pujayami. Om Srutyayai Namaha Shrotre Pujayami. Om Aksharubinne Namaha Alaghan Pujayami. Om Shivayai Namaha Shirah Pujayami. Om Shri Durgayai Namaha Sarvanyangani Pujayami. Om Shri Saraswatye Namaha Sarvanyangani Pujayami. Om Shri Mahalakshmi Namaha Sarvanyangani Pujayami. After that, just pray with your naivedyam, whatever the things available with you. Sauvarne davaratnadandajite patre gridam payasam bhakshyam panjavidam payodadiyudam rambavalambanagam शाखानामयुधं जलं रुचिकरं कर्पूरगण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्याम्ब त्वं श्रीगुरु। छत्रं चामरयोर्युगं व्यजनगं चादर्शघं निर्मलं वीणाभिरिवृदङ्गकाहलकला। गीतं च नृत्यं तदा। सृष्टाङ्घप्रणतिः स्तुतिर्बहुविधा एतत्समस्तं मम सङ्कल्पेन समर्पितं भगवती पूजां गृहाणस्तवे। आत्मा त्वं गिरिजामतिः सहचराः प्राणाः शरीरं गृहं पूजादे विषयोपभोगरचना निद्रा समाधिस्थितिः। सञ्चारपदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वाघिरा यद्यत्कर्म करोमि तत्तदखिलम् अम्बा तवाराधनम्। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधं विहितमविहितं वा सर्वमेतत्क्षमस्व। जय जय करुणाब्धे श्री महादेवी पाहि। After the regular puja, you have to chant this mantra. Om Ekaveni जपाघर्णपूरणघ्नागरास्थिता लम्बोष्टी कर्णिघा कर्णी तैलाभ्यक्तशरीरिणी वामपादो लसल्लोहलधाखण्डकभूषणा वर्धमूर्धध्वजा कृष्णा कालरात्रि भयङ्करी। ॐ दुर्गा सरस्वती सहित श्री महालक्ष्मी नमः। अद्य दिनदेवदायै श्री महालक्ष्मी नमः। After that, every day you can chant the Sapta Sloki. Whoever not able to chant all the 700 slokas, chant the Sapta Sloka of very important in Devi Mahatmyam. Om Jnaninama Vichedhamsi Devi Bhagavati Sa Baladagrisya Mohaya Mahamaya Prayachadi Durge Smuda Harati Bhitimasesha Jandoho स्वस्ते स्मुधामतिमतीव शुभां ददासि। दारिद्र्यदुःखभयहारिणि का त्वधन्या सर्वोपकारकरणाय सदार्द्रचित्ता। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते। शरणागतधीनार्थपरित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते। सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते। सर्वस्वरूपे सर्वेशी सर्वशक्तिसमन्विते भयेभ्यस्त्राहिनो देवी दुर्गे देवी नमोऽस्तुते। रोगानशेषानभहंस्तु दुष्टान् दुष्टादु कामान् सकलानभीष्टान् त्वामाश्रितानां न विबन्नराणां त्वामाश्रिताह्याश्रयधां प्रयाति। सर्वबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनं। सर्वं श्री दुर्गादेव्यर्पणमस्तु। श्री दुर्गा सरस्वती सहित श्री महालक्ष्मी नमः। अनेककोटि प्रार्थना प्रदक्षिण नमस्कारान् समर्पयामि। अनया पूजया श्री दुर्गा सरस्वती सहित श्री महालक्ष्मी प्रियधाम।